आम्। ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मादिभ्यो ब्रह्मविद्या सम्प्रदायकर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्धो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ नमो भगवते वैवस्वताय विष्णवे ब्रह्मविद्या च मृत्यवे ब्रह्मविद्याचार्याय नचिकेतसे च। सोनाली भगिनी भवती भाष्यं पठति। आं स्वामीजी। यच्छेन्नियच्छेद उपसंहारे प्राज्ञः विवेकी किम वाग्वाचम वागत्रोपलक्षणार्था सर्वेषाम् इन्द्रियाणां क्व मनसि मनसीतिच्छान्दं स दैर्घ्यम् तच्च मनः यच्चे प्रकाशस्वरूपे बुद्धौ आत्मनि बुद्धिर्हि मन आदि करणान्य प्रोतीत्यात्मा प्रत्यक्तेषां ज्ञानं बुद्धिमात्मनि महति प्रथमजे नियच्छेत् प्रथमजवत् स्वच्छ स्वभावक आत्मनो विज्ञानम् आपदे आपदयेत्यर्थः तम् आपादये आपादयेत् आपदे इत्यर्थः तं च महान्तम् आत्मानं यच्छेच्छान्ते सर्वविशेष प्रत्यस्तम्
प्रत्यस्तम इत रूपे प्रत्यस्मित प्रत्यस्तम इत रूपे प्रत्यस् प्रत्यस्तमित इति एकमेव पदमस्ति। प्रति उपसर्गपूर्वकम् अस्तमितम् इति प्रत्यस्तमितं भवति। समासः अस्ति अतः प्रत्यस्तमित। आम् प्रत्यस्तमित रूपे विक्रिये सर्वान्तरे अविक्री सर्व अविक्रिये सर्वान्तरे सर्वबुद्धि प्रत्यय साक्षिणी मुख्य आत्मनि। समीचीनम्। अत्र केन प्रकारेण प्रविलापनं करणीयम्, अर्थात यदा एवम् उच्यते नाहं मनः नाहं बुद्धिः नाहं देहः, तदा तस्य पृष्ठतः अहं कः इति बोधः आवश्यकः अस्ति। अन्यथा नाहं मनः इति कथनेन न भवति। अहं मनः नास्मि चेत् अहं कः अस्मि इति बोधः आवश्यकः भवति। तदा एव नाहं मनः इति वक्तुं शक्यते। अपरं च यदा श्रुतिः एवं वदति, प्रक्रियां दर्शयति, नेति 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 नेति, तर्हि न इति इत्युक्ते न एतत् ब्रह्म न एतत् ब्रह्म न एतत् ब्रह्म इत्युक्ते नैतदहं न एतदहं न एतदहम् एवं यदा निर्दिशति तदा द्विधा। एकं तु तत् यत् आत्मनि अनात्म आरोपणमस्ति तत् दूरीकरणमिति। दूरीक्रियते इत्युक्ते कथं क्रियते? यथा घृतमस्ति, घृते काचित् मक्षिका पतिता चेत् मक्षिकां निष्कास्य बहिः स्थापयामः। एवम् आत्मा अस्ति, आत्मनि अनात्मा पतितः, अतः अनात्मानं बहिर्निष्कास्य स्थापयामः मक्षिकावत् इति सम्भवति। एवं चेत् घृतमपि अस्ति मक्षिका अपि अस्ति, आत्मा अपि अस्ति अनात्मा अपि अस्ति, अतः आत्मा अपि अस्ति अनात्मा अपि अस्ति इति वदति चेत् द्वैतं भवति। द्वैतं यदा भवति तदा अद्वय सिद्धिः तु न भविष्यति एव। एवं चेत् आत्मा ब्रह्म चैतन्यं तु अद्वयम्, अतः तथा अपि वेदशास्त्र दृष्ट्या प्रमाण दृष्ट्या वेद प्रमाण दृष्ट्या उपनिषद प्रमाण दृष्ट्या तदपि न सिद्ध्यति। तर्हि तत्र भावः कः अस्ति? न इति यदा उच्यते तदा न एष आत्मा, अनात्मा एव यदा उच्यते तदा अनात्मा इत्युक्ते किम्? अनात्मा इत्युक्ते केवलं प्रतीति मात्रम् इति तत्र वगन्तव्यम्। यत्किमपि प्रतीयते सर्वमपि मायायाः कार्यमेव अस्ति। यतोहि भगवता भाष्यकारेण तत्र उक्तम् अतिगम्भीरा दुरवगाह्या विचित्रा माया चैयम् यदयं सर्वो जन्तुः परमार्थतः परमार्थसतत्वः अपि बोध्यमानः अपि आत्मानं नावगच्छति, अबोध्यमानः अपि अहं देहादिकम् अधिकृत्य स्वात्मानं जानाति, अमुकस्य पुत्रः इत्यादि रीत्या। एवं यदा उच्यते तदा तात्पर्यं किमस्ति? मायायाः एव एतत् सर्वं कार्यम् इत्युक्ते माया एव तत्तत् रूपेण परिणता सति एवं सर्वं दर्शयति इत्युक्ते मिथ्यास्ति, वास्तविकं नास्ति। वास्तविकं नास्ति
व्यावहारिकदृष्ट्या यत्किमपि वास्तविकं दृश्यते तत्सर्वमपि वास्तविकं तु नास्ति एव, परन्तु व्यावहारिकदृष्ट्या व्यवहारे तथा प्रतीयते। प्रतीयते चेदपि तत् सत्यं नास्ति, मिथ्या एव अस्ति इति बोधः। एतेन बोधेन एव तत्र देहमधिकृत्य न इति नेति इति वक्तुं शक्यते। मनः अधिकृत्य नेति, बुद्धिमधिकृत्य नेति। एवं इंद्रियादिकं सर्वमपि कार्यकरणसङ्घातम् अधिकृत्य नेति इति कथनं युक्तं भवति। इत्युक्ते एवं यदि बोधः प्राप्तः यत् देहस्य इत्युक्ते स्थूलदेहस्य सूक्ष्मदेहस्य च, अर्थात स्थूलदेहस्य आत्मा सूक्ष्मदेहः, यतो हि स्थूलदेहे चेतनता क्रियाशीलता एतद् यत् किमपि दृश्यते प्राप्यते तस्य पृष्ठतः कारणं किमस्ति? सूक्ष्मदेहः। सूक्ष्मदेहस्य स्थूलदेहेन सह सम्बन्धः। तस्मात् स्थूलदेहः अपि चेतनवत् प्रतीयते, तस्मिन् चैतन्यं प्रतिभाति, तस्मात् व्यवहारः संभवति। अतः स्थूलदेहस्य आत्मा इति, यस्मात् कारणात् स्थूलदेहः देहः भवति, तस्य आत्मा किं? सूक्ष्मदेहः। सूक्ष्मदेहः, सूक्ष्मदेहे एकैकं साक्षात् सूक्ष्मदेहस्य आत्मा इत्यपि द्रष्टुं शक्यते। एकैकम् अंशं स्वीकृत्य विचारं कुर्मः चेत् सूक्ष्मदेहे इन्द्रियाणि सन्ति। इन्द्रियाणि पराणि आहुः। इन्द्रियेभ्यः किं परम्? इन्द्रियेभ्यः मनः परम् इति अंशं विचारयामः। तर्हि इन्द्रियम् एकैकम् इन्द्रियम् अधिकृत्य तदिन्द्रियं मनसा विना कार्ये प्रवृत्तं न भवति। अर्थात तस्य इन्द्रियस्य अथवा तेषाम् इन्द्रियाणां पृष्ठतः तदात्मत्वेन किमस्ति? मनः अस्ति। एकैकम् इन्द्रियम् अधिकृत्य तदात्मत्वेन इन्द्रियात्मत्वेन मनः अस्ति। मनः मनसः अपि पृष्ठतः, अर्थात मन यत् अस्ति तस्य आत्मत्वेन, मनसः आत्मत्वेन किं? बुद्धिः। बुद्धिः इति वैयक्तिकं स्वीकुर्मः चेत् प्रत्येकस्य स्वस्य स्वस्य बुद्धिः उपाधिदृष्ट्या, वैयक्तिक उपाधिदृष्ट्या, पुनः समष्टिदृष्ट्या परमात्मनः ब्रह्मणः इत्युक्ते प्रजापतेः सृष्टिकर्तुः बुद्धिः महत्तत्वं यदुच्यते। आहत्य सूक्ष्मदेहः वैयक्तिक स्तरमधिकृत्य समष्टिस्तरदृष्ट्या विचारं कुर्मः चेत् समष्टिदेहः, समष्टिदेहे एव एते सर्वे सूक्ष्मदेहाः। इत्युक्ते व्यष्टि अंतःकरणं समष्ट्यन्तःकरणे निहितम्। व्यष्टिबुद्धिः समष्टिबुद्धौ निहिता। आहत्य व्यष्टिबुद्धिः व्यष्ट्यन्तःकरणम् अपि जडं, तस्मिन् एषा या चेतनता एतद्यत् चैतन्यत्वं प्राप्यते तदपि कुतः? परमात्मनः एव। अतः तस्य अपि मूलं कारणं किमस्ति? परमात्मा। परमात्मनः ऐक्यं प्राप्य एव अंतःकरणमपि अंतःकरणं भवति, अन्यथा अंतःकरणमिव किमपि नास्ति। एवं चेत् एकस्य अनन्तरम् एकम् इति आत्मतया यदा पश्यामः
तर्हि अन्ततो गत्वा अनात्मानम् अधिकृत्य यदेकैकं तादात्म्यं प्राप्तमासीत् तस्य तादात्म्यस्य प्रविलापनं कृतम्। कथं करणीयमिति सूचितं, सूचयित्वा एवं करोतु इति पुनः सा विधि सः विधि अपि दर्शितः पूर्वमन्त्रे। यच्चेत् वाङ् मनसि, वाङ् वाङ् अर्थात् इन्द्रियम् एकम् उपलक्षणार्थं, वाङ् इति कर्मेन्द्रियमेकं, कर्मेन्द्रियम् उच्यते चेत् ज्ञानेन्द्रियमपि तत्र स्वीकरणीयम्। अर्थात ज्ञानेन्द्रियाणि कर्मेन्द्रियाणि एतानि सर्वाणि अपि कुत्र स्थापनीयानि, कुत्र नियोजनीयानि, मनसि नियोजनीयानि। अतः मनसि यच्छेत्, नियोजयेत्, स्थापयेत् इत्युक्ते लयं कुर्यात् इत्यर्थः। इन्द्रियादीनां लयः प्राप्तः कुत्र, मनसि। इदानीं मनः मनः स्वीकृत मनः स्वीकृत्य विचारः क्रियते, तदा मनः अपि कुत्र यच्छेत्, ज्ञाने प्रकाश स्वरूपे आत्मनि अर्थात व्यष्टिबुद्धौ। पुनः व्यष्टिबुद्धिं कुत्र स्थापयेत्, समष्टिबुद्धौ। समष्टिबुद्धिं कुत्र स्थापयेत्, अधिष्ठान चैतन्यम्। अस्माभिः वारं वारं यस्य विचारः कृतः, चिन्तनं कृतम्, अधिष्ठान चैतन्यम् इति एकम्। सूक्ष्म शरीरम् अंतःकरणम् लिंगदेहः इति अपरम्। तस्मिन् लिंगदेहे सूक्ष्म शरीरे अंतःकरणे अधिष्ठान चैतन्यस्य आभासः प्रतिबिंबनम् इति अपरम्। प्रतिबिंबन आभास अनन्तरम् एव अंतःकरणस्य अहंता इति, इत्युक्ते आभासस्य च अंतःकरणस्य च ऐक्यं प्राप्य सर्वः व्यवहारः प्रमातृप्रमेय इत्यादि व्यवहारः ततः एव संभवति। एवं एषा प्रक्रिया आहत्य अन्ततो गत्वा अंतःकरणं यदस्ति तस्य तज्जडं तस्य व्यवहाराय मूलं कारणं किम् अभवत्, चैतन्यस्य आभासः प्रतिबिंबनम्। इदानीं प्रतिबिंबम् अपि कस्य भवति, बिंबस्य। प्रतिबिंबं बिंबं त्यक्त्वा न तिष्ठति। दर्पणे मम मुखं दृश्यते, अहम यदि ततः अपसरामि चेत् मम मुखं तत्र न भविष्यति। अतः प्रतिबिंबस्यापि मूलं कारणमस्ति बिंबम्। बिंबं यदा प्राप्नोति तदा स्वरूपतः बिंबम् अर्थात आत्मा चैतन्यं ब्रह्म न तु क्रियायुक्तः न च गुणयुक्तः न च देहयुक्तः न च जन्म मृत्यु इत्यादि विकारादि सहितः, न तस्मिन् विकाराः। अतः अविक्रियः आत्मा इति तत्र अहमेव इति सिद्ध्यति। एवं सर्वेषां प्रविलापनम् इति मंत्रे दर्शितम्। ज्ञानम् इत्युक्ते एतद्यत् व्यष्टि प्रकाश रूप ज्ञानं बुद्धिः अस्ति तद् महति नियच्छेत्। पुनः यत् महत् तत्त्वम् इत्युक्ते समष्टि बुद्धि समष्ट्यन्तःकरणमस्ति तद् शान्ते आत्मनि इत्युक्ते परमात्मनि। केन माध्यमेन, आभासद्वारा। यथा उक्तं बिम्बः बिम्बः इत्युक्ते किं, प्रतिबिम्बः एव बिम्बः। बिम्बं विहाय प्रतिबिम्बत्वं न संभवति। अतः तस्मिन् मूल परमात्मनि बिम्बे तत्र अस्माकं एतेषां सर्वेषां प्रविलापनं यदा जातम् इत्युक्ते
नेति नेति इति प्रक्रियया अन्ततो गत्वा किं सिद्धं भवति? अहं ब्रह्मास्मि इति सिद्धं भवति। एतत् एतावत् श्रुतिः उपदेशं कृत्वा समापयति। इतः परं ज्ञातम्, अतः सर्वे तत्पराः भवन्तु, लग्नाः भवन्तु, विचारयन्तु, अनात्मनां प्रविलापनं कुर्वन्तु। इत्युक्ते देहादि देहादितः आरभ्य सर्वमपि अनात्मजातं कुत्र स्थापयतु? क्रमशः एकैकं कृत्वा कुत्र स्थापनीयमस्ति? शान्ते आत्मनि ब्रह्मणि परावरे इत्यर्थः इति उक्तम्। इत्युक्ते माता श्रुतिः सर्वं वदितवती। किं करणीयमस्ति? एवं करोतु, एवं करोतु, एवं करोतु, एवं करोतु, तिष्ठतु इति उक्तम्। तथापि बालः आलस्यं करोति। यदा आलस्यं करोति तदा माता पुनः तर्जयति, तर्जयित्वा सम्यक् बोधयति। तत् अग्रिममन्त्रद्वारा पश्यामः। एकवारं भाष्यं पश्यामः। भाष्ये सन्दति अस्ति, एवं पुरुषः आत्मनि सर्वं प्रविलाप्य एवं पुरुषः आत्मनि सर्वं प्रविलाप्य नामरूपकर्मत्रयम् नामरूपकर्मत्रयम् यत् मिथ्या ज्ञान विजृंभितम् यत् क्रियाकारकफललक्षणम् क्रियाकारकफललक्षणम् स्वात्मयाथात्म्यज्ञानेन मरीच्युदकरज्जुसर्पगगनमलानिव मरीचिरज्जुगगनस्वरूपदर्शनेन एव स्वस्थः प्रशान्तात्मा कृतकृत्यः भवति। यतः अतः तद्दर्शनार्थम् एवं पुरुषः आत्मनि सर्वं प्रविलाप्य। एवं अर्थात इत्थम् एवं प्रकारेण पुरुषः इत्युक्ते अहं भवान् भवति। यः अधिकारी मुमुक्षुः सः पुरुषः इत्युक्ते जनः किं कुर्यात्? सर्वस्यपि प्रविलापनं कुर्यात्। सर्वस्यपि प्रविलापनं कुर्यात् इत्युक्ते नाम रूप कर्म त्रयम् इत्युक्ते नाम रूप कर्म एतत् सर्वमपि अथवा कर्म त्रयम् त्रयमिति पृथक् अर्थः स्वीक्रियते चेत् त्रिधा कर्माणि सन्ति मनसा वाचा इति इत्युक्ते मनद्वारा कर्म, वाणी द्वारा इत्युक्ते इंद्रियादि द्वारा कर्म, पुनश्च काया काया द्वारा देह द्वारा। तो कायया वाचा मनसा इति क्रमेण वक्तुं शक्नुमः। त्रिधा कर्माणि सन्ति। अथवा एतत्त्रयम् इत्युक्ते समग्र कर्म समूहम् अपरं च नाम रूप इति एतत्त्रयम्। एतत् सर्वमपि नाम रूप कर्म इति क्रमशः पश्यामः चेत् अस्माकं सर्वेषां किमपि नाम अस्ति खलु। तदनाम कस्य? आत्मनः वा देहस्य? देहस्येव। यतोहि देहः जन्म प्राप्नोति अनन्तरं तस्य देहस्य नामकरणं भवति। आत्मा तु
कतिवारं देहं प्राप्य भिन्न भिन्न नामानि प्राप्नोति। अतः एवं चेत् सर्वाणि नामानि एतस्य इति वक्तुं न शक्यते। परन्तु एतेन तादात्म्यापन्न देहस्य अस्ति। तानि सर्वाणि देहानि ते सर्वे देहाः तु इदानीं न सन्ति, एकः एव देहः। एवं भिन्न भिन्न नामानि देहम् अधिकृत्य चिन्तयामः चेत् देहस्य जगतः बाह्य इत्युक्ते आन्तं स्वीकृत्य देहम् अधिकृत्य इति चिन्तयामः चेत् देहस्य देहात् बहिः यत् दृश्यमानं सम्पूर्णं जगत् अस्ति तत्र एकैकं पदार्थम् अधिकृत्य चिन्तयामः चेत् तेषां नामानि। अन्ततो गत्वा एतत् सर्वं किमस्ति? मायायाः कार्यमेव अस्ति। अतः माया एव स्वीय आवरण विक्षेप शक्ति द्वारा जगतः रचनां करोति। अतः उत्पन्नस्य एतस्य जगतः नाम अस्ति, तस्य जगतः रूपमस्ति। मम एकं नाम चेत् मम एकं रूपं, भवतः किमपि अपरं नाम भवतः अपरं रूपं, भवत्याः अपरं नाम अपरं रूपम्। एवं सर्वेषां नाम रूपाणि सन्ति, नामानि सन्ति, रूपाणि सन्ति, नामानि सन्ति, रूपाणि सन्ति। प्रत्येकमपि पश्यामः चेत् सर्वः अपि स्वस्वदृष्ट्या यूनिक् एव अस्ति। सर्वः विलक्षणः, यूनिक् इत्युक्ते विलक्षणः एव अस्ति। परस्परं तस्य रूपं पश्यामः चेत् किञ्चित् वा भेदः भवति। पिता पुत्रयोः मध्ये अपि समानता दृश्यते, तथापि किञ्चित् भेदः भवति कार्यदृष्ट्या, बुद्धिदृष्ट्या, रूपदृष्ट्या। अतः सर्वः अपि स्वस्वरीत्या विलक्षणः एव भवति। एवं सर्वमपि इत्युक्ते सर्वाणि अपि नामानि, सर्वाणि अपि रूपाणि जगत् दृष्ट्या, बाह्यदृष्ट्या, आन्तरदृष्ट्या चेत् स्वस्य अपि नाम रूपम् इति। एतस्मिन् जन्मनि, पूर्वजन्मनि अथवा यत् किमपि जन्म भवतु, तानि सर्वाणि अपि नामरूपाणि यदि परिगण्यन्ते तर्हि तानि अपि सर्वाणि एतत् नाम रूप इत्यादिकं सर्वं पुनः नाम रूप इति वदन् यः अस्ति सः एव स्वस्य नाम विख्याताय कर्म करोति, स्वस्य देह संचालनाय कर्म करोति। यत्र यत्र ममता अस्ति इत्युक्ते एते मम इति तेषां कृते अपि करोति। आहत्य एतद् यद् नाम रूप जगत् अथवा नाम रूपे एतद् यत् किमपि वर्तते तयोः कृते तत् अर्थात् तस्य कृते कर्मणि व्याप्तिः तस्य भवति आत्मनः। अतः कर्तृत्वं ततः आगच्छति। कर्तृत्वं यदा आगच्छति अहं करोमि इति साधनानि एकत्रीकृत्य कर्म करोति। कर्म करोति चेत् कर्मणः फलं निश्चयेन लभ्यते। फलं लभ्यते चेत् हस्ते फलमस्ति, खादति अपि, भोगमपि करोति, अतः भोक्ता भवति। एवमेव तस्य जगतः वर्धनं, सृष्टिः समग्रम् एतत् जायमानं भवति। अतः नाम रूप कर्मत्रयम्, एतद् यद् नाम रूप कर्मत्रयमस्ति तत्सर्वं वास्तविकतया किमस्ति? मायायाः कार्यमस्ति। यत् मिथ्याज्ञानम् अर्थात् एतद् यदस्ति तद् यथा रज्जुः तत्र दृश्यमानः सर्पः, अतः सर्पः इति एतद् यत् ज्ञानमस्ति तत् ज्ञानं मिथ्या एव। तद्वत्
अधिष्ठान ब्रह्मणि परमात्मनि दृश्यमानं सर्वमपि मिथ्या एव। अतः मिथ्या ज्ञान विजृंभितम, मिथ्या ज्ञान द्वारा विजृंभितम अर्थात उत्पन्नम, यथा स्वप्ने सर्वम भिन्न भिन्न रूप दृश्यम इत्यादिकम उत्पन्नम भवति तद्वत् विजृंभितम, विजृंभितम इत्युक्ते उत्पन्नम विकसितम इत्युक्ते मायायाः कार्यं प्रलापः सर्वम् एतत् सर्वं यद् विजृंभितमस्ति तत् तत् कथमस्ति इति दर्शयति क्रियाकारक फललक्षणम्। अर्थात एतस्य स्वरूपं किमस्ति? क्रिया। अर्थात किमपि कर्म क्रियते, यदा कर्म क्रियते तर्हि तस्य कृते कारकानि आवश्यकानि। इत्युक्ते किमर्थं कर्म कुर्मः? फलम् आवश्यकं, तस्य कृते साधनम्। अतः कारकम् इत्युक्ते कति कारकाणि भवन्ति? भवन्तः स्मरन्ति? व्याकरणदृष्ट्या षट् कारकाणि भवन्ति खलु? कर्ता, कर्म, करणं, संप्रदानम्, अपादानम्, अधिकरणम् इति कारकाणि भवन्ति। इदानीं क्रियाकारक यदा उक्तं तदा एतानि षट् कारकाणि क्रियायाः कृते भवन्ति। अर्थात क्रियां कर्तुम् अहं कर्ता, कर्ता फलं प्राप्तुं किमपि तदेव कर्म, कर्मकरणाय साधनानि अतः करणं, कस्य कृते कर्म? संप्रदानं, कस्मात् कर्म? अपादानं, कस्मिन् क्रियते सर्वं? तदेव अस्ति अधिकरणम्। अतः एकेन पदेन किमुच्यते? कारकम्। क्रियाकारक फललक्षणम्। अर्थात क्रिया इत्युक्ते तानि कर्माणि तानि यानि यथावत् क्रियन्ते तत् कर्तुं तदर्थम् एतद् यत् पदं सूचयति इत्युक्ते धातुरिति तदेव अस्ति क्रिया। तदेव क्रियापदं वा इति वयं व्यवहारं कुर्मः। यथा भुङ्क्ते इति क्रिया किमस्ति? भोजनं दर्शयति। गच्छति इति क्रिया गमनं दर्शयति। एवं एताः सर्वाः क्रियाः यदा गच्छति, गच्छति चेत् किमस्ति? गच्छति चेत् स्थानं प्राप्नोति, कुत्रचित् गच्छति, अतः तस्य फलं भवति। क्रियाकारक फलस्वरूपम् स्वात्मयाथात्म ज्ञानेन। अर्थात इदानीम् अहं कर्ता अस्मि, कर्म करिष्यामि, कर्मणः एतत् फलं भविष्यति, एतेन अहं सुखी भविष्यामि इत्यादि रीत्या एतद् तस्य एषः यः बोधः ज्ञानमस्ति तत् वस्तुतः एतद् ज्ञानं किमस्ति? अज्ञानमेव अस्ति। मायया वास्तविकं न जानाति, वास्तविकं न जानाति। अतः अत्र किमुच्यते? मिथ्या ज्ञान विजृंभितम्। मिथ्या ज्ञान द्वारा एव विकसितम् एतत् सर्वं क्रियाकलापम्। एतत् यत् मिथ्या अस्ति निरर्थकं तद् कदा दूरं गच्छति? आत्मयाथात्म्य ज्ञानेन। यदा वयम् आत्मनः स्वरूपम् अवगच्छामः, अस्माकं स्वरूपबोधः भवति, तदा तस्मात् कथं गच्छति? दृष्टान्तं दर्शयति। मरीचि उदक रज्जु सर्प गगनमलानीव। दृष्टान्तत्रयमस्ति। यथा मृगमरीचिका भवति। मरीच्युदक इत्युक्ते मरुभूमौ जलदर्शनम् इति मृगमरीचिका उच्यते। मृगमरीचिकावत् अथवा रज्जु सर्पवत्। रज्जुः रज्ज्वायाः उपरि सर्पदर्शनं, रज्ज्वायां सर्पः इति प्रतीतिः। रज्जु सर्पवत् अथवा गगनमलानि इव। आकाशः मलिनः यथा दृश्यते, धूम्रः दृश्यते, मलिनः दृश्यते, आकाशे मालिन्यमिति।
आकाशे मालिन्यं न संभवति कदापि। आकाशः असङ्गः अस्ति। सङ्गः चेतेव तत्र मालिन्यं वा संस्कारः वा संभवति। असङ्गे कथं संभवति? तथापि वयं दृष्ट्वा वदामः आकाशः मलिनः इति। आकाशः नीलः दृश्यते। आकाशस्य वर्णः इति न कोऽपि वर्णः, तथापि आकाशः नीलवर्णः इति दृश्यते, कटाः इव दृश्यते। अतः भिन्न भिन्न आरोपणम् अस्माकं द्वारा क्रियते, परं तत्र नास्ति एव। इत्युक्ते मरुभूमिव, यथा मरुभूमौ जलं दृश्यते पर अस्ति, अथवा रज्जुसर्प इव, अथवा आकाशमिव यथा आरोपणं क्रियते, तद्वत् मरीचि रज्जु गगन स्वरूप दर्शनेनैव। एकवारं यदा मरीचिः, मरीचिम् अर्थात् मरुभूमिं यदा पश्यति, साक्षात् तत्र गत्वा यदा पादं स्थापयति, तदा न पङ्कः वर्तते, न जलं वर्तते, न आर्द्रता वर्तते, किमपि नास्ति, स्पष्टता भवति। स्पष्टज्ञानं कदा भवति? मरुभूमेः ज्ञानात् एव। तत्र या मृगया दृश्यते स्म, सा मृगया इदानीं नास्ति। अतः तद्वत् इत्युक्ते मरीचि ज्ञानेन तथैव रज्जु ज्ञानेन सर्पनिवृत्तिः भवति। तथैव गगनस्य स्वरूपम्, आकाशस्य स्वरूप ज्ञानेन किं भवति? तत्र मालिन्यम् इति निवृत्तं भवति। मालिन्य रूप आरोपणं, सर्परूप आरोपणम्, अथवा जलम् इति यत्र आरोपितम् अस्ति, एतेषां सर्वेषां तेषां स्वरूप दर्शनेन, पृथिव्याः स्वरूप दर्शनेन, रज्ज्वायाः स्वरूप दर्शनेन, आकाशस्य स्वरूप दर्शनेन एतद् यद् आरोपणम् अस्ति तत् सर्वम् अपि आरोपणं यथा दूरं गच्छति तद्वत्। इत्युक्ते स्वात्मानं स्व आत्मया आत्मयाथात्मज्ञानेन स्वस्थः। स्वस्थः इत्युक्ते स्वस्मिन् तिष्ठति इति स्वस्थः। स्वस्मिन् तिष्ठति इत्युक्ते अहं ब्रह्म, ब्रह्म परमात्मनि न केऽपि विकाराः। ब्रह्म स्वयं अजः, यस्य जन्म नास्ति, तस्य मरणादि विकाराः कथं संभवन्ति? अतः अहं मरणं प्राप्स्यामि इति विचारः चेत् अस्वस्थः भवति। मम मरणमेव नास्ति तर्हि कथम् अस्वस्थः? अर्थात् मृत्युभयं नास्ति, देहभयं नास्ति। अतः कुत्र तिष्ठति? आत्मनि स्वस्वरूपे एव। मम स्वरूपं किमस्ति? मम स्वरूपमेव अस्ति ब्रह्म चैतन्यम्। अतः अहं तस्मिन् अस्मि चेत् स्वस्थः। चैतन्यं त्यक्त्वा, ब्रह्म त्यक्त्वा, स्वरूपं त्यक्त्वा यदा अहम् इन्द्रियादिषु भविष्यामि तदा मूकः बधिरः भविष्यामि। यदा अहं जगति भविष्यामि तदा जगतः दृष्ट्या एव मम बोधः। तदानीम् अहममुकः, अहममुकः, अहं गच्छामि, आगच्छामि, सर्वः व्यवहारः। अतः तदेव दर्शयति। तस्मात् स्व आत्म याथात्म्य इत्युक्ते यथा अस्ति मूलभूत ज्ञानेन अहं स्वस्थः। अहं कुत्र इदानीं स्थितः अस्मि? स्वस्वरूपे, अर्थात् चैतन्ये ब्रह्मणि परमात्मनि इति। एवं चेत् इदानीं मम मनसि कोऽपि संकल्पः विकल्पः नास्ति। अतः सर्वविकल्परहितः यदा भवति तदा उच्यते प्रशान्तात्मा, गभीरः, अर्थात् सर्वविकाररहितः, कृतकृत्यः भवति। एवं चेत् कृतकृत्यः इत्युक्ते
यत् किमपि कृत्यं, कृत्यम् इत्युक्ते कर्तुं योग्यं कृत्यं, यत् किमपि मया करणीयमासीत् सर्वं कृतम्, इदानीम् अलं पर्याप्तम् इति यदा बुद्धिः भवति तदा उच्यते कृतकृत्यता। कृतकृत्यता प्राप्ता इत्युक्ते कृतकृत्यः अहम्, इदानीं मया किमपि करणीयं नास्ति, न किमपि प्राप्तव्यम् अस्ति, कृतकृत्योऽहम् इति भवति। यतः इत्युक्ते यस्मात् कारणात्, यस्मात् कारणात् इत्युक्ते आत्म याथात्म्य ज्ञानेन बोधेन यदा एवं भवति, यदा एवं भवति परिणामतः सः किं करोति, नाम रूपादिकं सर्वमपि आत्मनि प्रविलाप्य, आत्मनि प्रविलापनं करोति, प्रविलापनं कृत्वा एवं स्वरूप बोध द्वारा, अतः, अतः अर्थात एतस्मात् कारणात् स्वरूप बोधेन तद्दर्शनार्थम, इदानीम एषा अवस्था कदा प्राप्यते, यदा मम स्वरूप बोधः भविष्यति तदा। मम स्वरूप बोधः इत्युक्ते अहं ब्रह्मास्मि इति बोधः, अहमेव चैतन्यं ब्रह्म परमात्मा इति, इत्युक्ते तद् ब्रह्म यत् निर्गुणम् अक्रियम् अरूपम् अजम् इति ब्रह्म तदेव अहमस्मि, न तु इदम् इदानीम् एतद् यत् मयि आरोपितमस्ति तत् आरोपणं दृष्ट्वा अहं चिन्तयन् अस्मि, न तथा इति तात्पर्यमस्ति। अतः आत्मस्वरूपावबोधेन तत् दर्शनार्थ आत्मस्वरूपावबोधं प्राप्नोतु, यतो हि श्रुति माता सर्वम् उक्तवती, इतः परम् अस्माभिः तत् करणीयमस्ति। अतः तत् कर्तुं माता श्रुतिः किं करोति, तत् दर्शनार्थम् अनाद्य विद्या प्रसुप्ता, अनाद्य विद्या प्रसुप्ताः इत्युक्ते एषा या अनादि अविद्या अस्ति, एतया अविद्यया अनादि अविद्यया अनादि कालतः हे जीव, हे पुत्र, त्वं प्रसुप्तोऽसि, निद्रायामसि, उत्तिष्ठ, उत्तिष्ठत, हे जन्तवः, हे सर्वे जीवाः उत्तिष्ठन्तु इति श्रुतिः बोधयति। मंत्रं पश्यामः। उत्तिष्ठत जाग्रत प्राप्य वरान् निबोधत, उत्तिष्ठत जागत निबोधत। क्षुरस्य धारा निशिता दुरत्यया, क्षुरस्य धारा निशिता दुरत्यया। दुर्गम पथस्तत्कवयो वदन्ति, दुर्गमस्तकवयो वदन्ति। उत्तिष्ठत क्रियापदमेव अस्ति, मध्यमपुरुषे बहुवचने लोट्लकारे। उत्तिष्ठत जाग्रत वरान् प्राप्य निबोधत इति। क्षुरस्य धारा निशिता दुरत्यया, दुर्गम पथः तत्कवयो वदन्ति इति अत्र पदच्छेदः एव अस्ति। उत्तिष्ठत जाग्रत प्राप्य वरान् निबोधत। क्षुरस्य धारा, अत्र एकं पदम्, एकस्य पदस्य अध्ययनं कुर्मः। यथा क्षुरस्य धारा, यथा इति पदं स्वीकुर्मः। यथा क्षुरस्य धारा निशिता दुरत्यया, यथा इति पदम् अध्याहृतम्, अतः यथा तेन सह तथा।
तथा दृष्टान्तं दर्शयामः। यथा क्षुरस्य धारा निशिता दुरत्यया तथा तत् दुर्गम पथः इति कवयः वदन्ति इति अन्वयः। तत् तथा तत् दुर्गम पथः इति कवयः वदन्ति। शब्दार्थं पश्यामः एकवारम्। उत्तिष्ठत श्रुतिः एव वदति। उत्तिष्ठत इत्युक्ते सन्नद्धाः भवन्तु, अथवा एकवचने स्वीकुर्मः चेत् सन्नद्धो भव। वैयक्तिकम् एकवचनान्तं रूपं सन्नद्धो भव। एकैकस्य कृते कथनं सर्वेषां कृते अस्ति, परन्तु अहं मम कृते स्वीकरोमि चेत् सन्नद्धो भव इति। जाग्रत सावधानाः भवन्तु इत्युक्ते एकवचने चेत् सावधानो भव। जाग्रत अत्र जाग्रत इत्युक्ते निद्रां त्यक्त्वा निद्रायामस्ति अतः जागरणं कारयति इति नास्ति। अलार्म स्थापयित्वा तद्वत्। अत्र किमस्ति, सः जागृतः अस्ति, निद्रायां नास्ति चेदपि अज्ञाननिद्रायाम् अस्ति, अज्ञाने एव अस्ति। अतः अत्र जागरणम् इत्युक्ते बोधः इति। तया दृष्ट्या सावधानो भव इति कथनं युक्तं भविष्यति। सावधानो भव, सावधानाः भवन्तु, सावधानो भव। वरान् प्राप्य, वरान् वरान् इत्युक्ते श्रेष्ठान्, वरम् इति श्रेष्ठं, श्रेष्ठं श्रेष्ठान् प्राप्य। श्रेष्ठान् प्राप्य किमर्थम् उच्यते, यतोहि आत्मतत्त्वबोधं यदि ज्ञातुम् इच्छति तर्हि XYZ द्वारा न प्राप्यते। कश्चन विद्वान् आवश्यकः। तादृशाः ये विद्वांसः सन्ति आत्मज्ञानिनः अनुभविनः तान् प्राप्य इत्यर्थः। अतः वरान् श्रेष्ठान् तादृशान् जनान् आचार्यान् प्राप्य इत्युक्ते उपलभ्य। निबोधत, निबोधत इत्युक्ते अवगच्छत। किम्, आत्म अनात्म विषयम्। अनात्मा इति किम्, आत्मा इति किम्, आत्मनि अनात्मनः आरोपणम् इति कथम्, माया इति किम्, मायायाः कार्यमिति किम्, कथम् एषा स्थितिः प्राप्ता इति सर्वं तेषां पुरतः उपविश्य निबोधत, सर्वमपि अवगच्छत। किमर्थम् इति दृष्टान्तद्वारा सूचयति श्रुतिः। यथा, यथा इत्युक्ते इव। यथा क्षुरस्य धारा, क्षुरस्य धारा इत्युक्ते क्षुराग्रभागः, क्षुरः, क्षुरः इत्युक्ते यथा क्षुरिका स्त्रीलिङ्गे अस्ति, क्षुरः पुल्लिङ्गे, क्षुरः क्षुरिका। क्षुरिकायाः धारा कथं भवति, क्षुरिकायाः धारा, धारा इत्युक्ते अग्रभागः इत्युक्ते तस्य शार्पनेस् यथा भवति, तीक्ष्णता यथा भवति, तथा तीक्ष्णतां दर्शयितुं पदप्रयोगः कृतः अस्ति निशिता। निशिता इत्युक्ते सम्यक् तत्र शार्पनेस् आनीतमस्ति इत्युक्ते तस्य धारा सम्यक् निशिता इत्युक्ते तीक्ष्णीकृता अस्ति, तीक्ष्णीकृता निशिता। इदानीं तस्य उपरि चलनीयमस्ति। निशिता एषा या छुरिका अस्ति तस्याः उपरि चलनं कथं भवति, सरलम्। अध्यात्म मार्गे यात्रा करणीया इत्युक्ते निशिता तीक्ष्णीकृता छुरिका तस्याः उपरि चलनम् इव इति बोधं दर्शयति। दुरत्यया, दुरत्यया इत्युक्ते दुःखेन दुस्तरेण गम्या, अत्यया गमनम् इति दुरत्यया। तथा तद्वत् अर्थात यथा निशितायाः क्षुरिकायाः उपरि चलनं गमनं सरलं नास्ति, तद्वत् तथा तद्वत्
तत्पथः तत्पथः इत्युक्ते तत्त्वज्ञानमार्गः अध्यात्ममार्गः आत्मबोधमार्गः तत्त्वबोधमार्गः दुर्गमिति दुर्गम इत्युक्ते दुःखेन गम्यते इति अर्थात दुस्सम्पाद्यम् इति श्रुति वदति हे पुत्र एवं कवयः वदन्ति इति कवयः वदन्ति कवयः इत्युक्ते मेधाविनः ज्ञानिनः क्रान्तदर्शिनः वदन्ति कथयन्ति सिंपली पश्यामः चेत् माया एव माता अस्ति माया एव माता अस्ति अर्थात् श्रुतिरूपेण उपदेशं कुर्वती माता अपि माया एव अस्ति माया स्वपुत्रान् इत्युक्ते माया द्वारा रचिताः एते सर्वेपि तान् सर्वान् पुत्रान् माया एव वदति हे पुत्र उत्तिष्ठत सावधानो भव एवं प्रकारेण यदि संसारे एव स्थातुम् इच्छति चेत् तिष्ठतु पर्याप्त मात्रायाम् अस्ति सर्वं परन्तु यदि संसारात् भवान् इदानीं पर्याप्तम् इति चिन्तयति अलम् इति चिन्तयति अत्र वृथा एव भ्रमणम् इति अस्ति बहिरागन्तुम् इच्छति मोक्षं यदि इच्छति तर्हि तादृशाः ये ज्ञानिनः आचार्याः सन्ति तेषां शरणं गच्छ तत्र गत्वा सम्यक् शास्त्राध्ययनं कुरु आत्मावबोधं प्राप्नोहि इत्यर्थः भाष्यं पश्यामः अनाद्य विद्या प्रसुप्ताः उत्तिष्ठत हे जन्तवः आत्मज्ञानाभिमुखाः भवत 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 लोट्लकारस्य भूधातोः लोट्लकारस्य बहुवचन रूपमस्ति भवत जाग्रता ज्ञान निद्रायाः घोर रूपायाः सर्वानर्थ बीज भूतायाः क्षयं कुरुत कथम प्राप्य उपगम्य वरान् प्रकृष्टान् आचार्याः आचार्यान् इति करोतु आचार्यान् तद्विदः तदुपदिष्टं सर्वान्तरम् आत्मानम् अहमस्मि इति निबोधत अवगच्छत अनाद्य विद्या प्रसुप्ताः यतो हि संसारे व्यवहारे रताः सर्वेपि तेषां व्यवहारे मग्नतायाः कारणं किमस्ति स्वरूप अनवबोधः एव अस्ति स्वरूपस्य अज्ञानात् एव संसारे व्यवहारे सन्ति स्वरूपस्य अनवबोधः तदर्थं कारणं किमस्ति अनादि अविद्या अनादिकालतः अतः अनादि प्रसुप्तः अनादिकालतः सुप्तः इति प्रकर्षेण सुप्तः एवं अविद्या एव तस्य कारणमस्ति अविद्या अपि ह्यः परह्यः प्राप्ता इति नास्ति अनादिकालतः अस्ति अतः अनादिकालतः एतावत् पर्यन्तं वयं जन्म मरणम् इत्येव कुर्वन्तः स्मः अतः अनादि अविद्या द्वारा प्रसुप्ताः हे पुत्राः सर्वेपि जन्तवः इत्युक्ते जीवाः
सर्वेपि जीवाः इत्युक्ते मम पुत्राः उत्तिष्ठत। उत्तिष्ठत इत्युक्ते आत्मज्ञानाभिमुखाः भवतु, आत्मज्ञानाभिमुखतां प्राप्नोतु। यथा गुरुकुले प्रातः काले ब्राह्म मुहूर्ते सर्वेषां छात्राणां जागरणं क्रियते। शीघ्रमुत्तिष्ठन्तु, स्नानं कुर्वन्तु, स्नानं कृत्वा आगच्छन्तु, सन्ध्यावन्दनं कुर्वन्तु, सन्ध्यावन्दनानन्तरम् अनन्तरं पुनः पाठः प्रारभ्यते, वेदाध्ययनम् इत्यादिकं। तद्वत् माता अत्र वदति उत्तिष्ठन्तु सर्वेपि। किमर्थम्? आत्मज्ञानाभिमुखाः भवन्तु इत्युक्ते आत्मज्ञानाय सर्वे तत्पराः भवन्तु, अभिमुखाः भवन्तु, आत्मज्ञानं प्राप्नुवन्तु। जाग्रत, यत् उत्तिष्ठत इति एकवारम् उक्तम्, तथापि आलस्यम् अस्ति, अतः जाग्रत। यथा गृहे उच्यते उठो जागो, उत्तिष्ठत जाग्रत, उत्तिष्ठत अनन्तरमपि किमुक्तं? जाग्रत। जाग्रत इत्युक्ते अज्ञान निद्रायाः घोर रूपायाः सर्वानर्थ बीजभूतायाः क्षयं कुरुत। इत्युक्ते अज्ञान निद्रा एषा या अस्ति, एताम् अज्ञान निद्राम्, अज्ञान रूप निद्राम् घोर रूपा अस्ति। इत्युक्ते तथा घोर निद्रा अस्ति, कतिवारम् उच्यते चेत् कष्टं प्राप्नोति चेदपि, दुःखं प्राप्नोति चेदपि तत्रैव तिष्ठति। यावदपि दुःखमस्ति, एकः पंडितः विद्वान् कश्चन एकवारम् अटन् वने कश्चन एकः सन्यासी आसीत्, दर्शनाय गतवान्। तत्र गत्वा सः सर्वम् आत्मनिवेदनं कृतवान्। अहमेवम् अध्ययनं कृतवान् अस्मि, नैयायिकः अस्मि, वेदान्ती अस्मि, एतत् सर्वमपि अहं सम्यक् जानामि इति सर्वमपि उक्त्वा अन्ततो गत्वा पुनः किञ्चित् कालानन्तरं पुनः तदेव संसाररोदनं। यावदपि किमपि कुर्मः, गृहे सर्वं बहु क्रियते, तथापि पुत्रान् पाठयितुं क्लेशः अस्ति, बालान् तेषां पोषणमपि सर्वं क्लेशः एव अस्ति, पत्न्याः अपि याचनाः डिमाण्ड्स् बहु सन्ति। एतत् सर्वमपि निवेदितवान्। यतोहि उत्तम पात्रं प्राप्तवान् सन्यासी, तस्य पुरतः कथने सम्यक् अस्ति। अन्ततो गत्वा सन्यासिनः मनसि दया उत्पन्ना। सः उक्तवान्, अस्तु भवान् इदानीम् एवं चेत् अहं किञ्चित् धनव्यवस्थां करोमि, परिवारे धनं दत्वा इदानीं मुक्तः भवतु। अस्ति जानाति, किञ्चित् पाठयतु, स्वस्य चिन्तनं करोतु, एकान्ते उपविशतु। वनमेव गच्छतु इति न, गृहे अपि एकान्तेन उपविश्य किञ्चित् चिन्तयतु इति उक्तवान्। सः गतः। सप्ताहानन्तरं भिक्षार्थं गच्छन् आसीत्। तस्य गृहमार्गद्वारा एव अग्रे गच्छन् सन्यासी किं पश्यति? एका खट्वा अस्ति, रज्जु निर्मिता खट्वा। तस्य रज्ज्वा शिथिला जाता अस्ति, अतः खट्वायाः आकारेण अपि एवम् अस्ति। इत्युक्ते साक्षात् शयनमपि न शक्यते, तथा अस्ति। एवं प्रकारेण तत्र सः सुप्तः अस्ति। तस्य उदरे एकः बालः तत्र कूर्दनं करोति, पादयोः कर्षणम् एकः बालः करोति, वक्षस्थले एकः बालः तबलावादनं करोति, शिरसि कल्वाटः अस्ति, तत्र एकः बालः पुनः अपरां मृदङ्गवादनमेव करोति। तत्र सर्वे बालाः हसन्ति, सोऽपि हसति। एषः तत्र यदा पश्यति सन्यासी, अनन्तरं सः किं वदति तं दृष्ट्वा, सन्यासी महोदय दृष्टवान् खलु, एषः संसारः अस्ति, एतत् सुखं कुत्र प्राप्यते? केवलम् अत्रैव प्राप्यते। अर्थात् एवं जगत् अस्ति। यावदपि बोधनं क्रियते, यावदपि उपदेशः क्रियते, पुनः
रतिः तु तत्रैव भवति सर्वेषाम्। एतमेव अंशमत्र दर्शयितुं किमुक्तम्, घोररूपा एषा अनादि अविद्या अस्ति, अज्ञान निद्रा अस्ति। एतस्याः घोररूपायाः अज्ञान रूपायाः इत्युक्ते एषा या निद्रा अस्ति, एषा निद्रा सर्व अनर्थ बीजभूता अस्ति। इत्युक्ते जीवने यावदपि अनर्थः इत्युक्ते यत् किमपि दुःखं कष्टम् इति अनर्थः, न अर्थः इति अनर्थः। अर्थः इत्युक्ते प्रयोजनं पुरुषार्थः, सुखम्, एतत् सर्वमेव अनर्थरूपमस्ति। अर्थात् अनर्थरूपम् एतत् सर्वमपि, एतद् यज्जातमस्ति तस्य मूलं किमस्ति, अज्ञाननिद्रा एव अस्ति। यतः सः बोधं प्राप्तुमपि सिद्धः नास्ति। अतः सर्वानर्थबीजभूता एषा अज्ञानया घोररूपा अज्ञाननिद्रा अस्ति। एताम् अज्ञाननिद्राम्, एता बीजभूतायाः घोररूपायाः अज्ञाननिद्रायाः क्षयं कुरुत, इत्युक्ते अज्ञाननिद्रां नाशयतु इत्यर्थः। कथं नाशनं करणीयमस्ति तदग्रे उच्यते। मंत्रस्य अग्रिमपङ्क्तिः अस्ति, तृतीय चतुर्थ चरणं यदस्ति, क्षुरस्य धारा प्राप्य प्रथम प्राप्य वरान् ज्येष्ठान् श्रेष्ठान् आचार्यान् प्राप्य इति तृतीय शब्दस्य व्याख्या अनन्तरं क्रियते। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। हरि ओम श्री गुरुभ्यो नमः। हरि ओम। नमस्कार स्वामीजी, शुभ दिनम्। नमस्ते। धन्यवादः स्वामी। हाँ प्रणाम स्वामीजी। ओम ओम नारायण। अस्तु तर्हि दृग्दृश्यविवेकवर्गे पुनः मेलनम्। अस्तु, धन्यवादः स्वामी। मिलामः। ओम।